श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्येदं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारश्रवन्त्येव यन्मूर्त्या शर्करायितं। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारश्रवन्त्येव यन्मूर्त्या शर्करायितं। विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवासदयां बोधिपरिवाह परम्परां। कृतिनः कमलावासकारुण्यैकान्तिनो भजे धत्ते यत्सोक्तिरूपेण त्रिवेदे सर्वयोग्यतां। पराशरमुखान् वन्दे भगीरथनये स्थितान् कमलाकान्तकारुण्यगङ्गाप्लावितमद्धितान्। अशेषविघ्नशमनमनेकेश्वरमाश्रये श्रीमतः करुणाम्बोधौ शिक्षाश्रोतैवात्थितम्। समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिवरूपिणीं। वन्दे वृषगिरीशस्य महिषीं विश्वधारिणीं तत्कृपाप्रतिघातानां क्षमया वारणं जया। निशामयतु नाम नीलायद्भोगपटलैर्ध्रुवं भावितं श्रीनिवासस्य भक्तदोषेष्वदर्शनं। कमप्यनवधिं वन्दे करुणावरुणालयं वृषशैलतटस्थानां स्वयं व्यक्तिमुपागतम्। अकिञ्चन निधिं सूतिम् अपवर्गत्रिवर्गयोः अञ्जनाद्रीश्वरदयामभीष्टौमि निरञ्जनाम्। अनुचर शक्त्यादिगुणाम् अग्रेसरबोधविरचितालोकाम् स्वाधीन वृषगिरीशां स्वयं प्रभूतां प्रमाणयामि दयाम्। अपि निखिललोकसुचरितमुष्टिन्धय दुरितमूर्च्छनाजुष्टं सञ्जीवयतु दये माम् अञ्जनगिरिनाथरञ्जिनी भवति। भगवति दये भवत्या वृषगिरिनाथे समाप्लुते तुङ्गे अप्रतिघमज्जनानाम् अस्तालम्बो मदागसामृग्यः। कृपणजनकल्पलतिकां कृतापराधस्य निष्क्रियामाद्यां वृषगिरिनाथदये त्वां विदन्ति संसारतारिणीं विबुधाः। वृषगिरिगृहमेधिगुणाः बोधबलैश्वर्यवीर्यशक्तिमुखाः दोषा भवेयुरेते यदि नामदये त्वया विना भूताः। आसृष्टिसन्ततानाम् अपराधानां निरोधनीं जगतः पद्मासहायकरुणे प्रतिसञ्चर केलिमाचरसि। अचितविशिष्टान् प्रलये जन्तो न बलाख्य जातनिर्वेदा करणकलेवरयोगं वितरसि वृषशैलनाथ करुणे त्वम्। अनुगुणदशार्पितेन श्रीधरकरुणे समाहितस्नेह समयसि तमः प्रजानां शास्त्रमयेन स्थिरप्रदीपेन। रूढा वृषाचलपदेः पादे मुखकान्ति पत्रलच्छाया करुणे सुखयसि विनतान् कटाक्षपिटपैः करापचेयफलैः। नयने वृषाचलेन्दोः तारामैत्रीं दधानया करुणे दृष्टस्त्वयैव जनिमान् अपवर्गमकृष्टपच्यमनुभवति। समयोपनतैस्तव प्रवाहैः अनुकम्पे कृतसंप्लवाधरित्री शरणागत सस्यमालिनीयं वृषशैलेश कृषिबलन्धिनाते कलशादधि सम्पदा भवत्याः
करुणे सन्मति मंथ संस्कृतायाः अमृतांशमवैमि दिव्यदेहम् मृतसञ्जीवनमञ्जनाचलेन्दोः जलधेरिव शीतता दये त्वं वृषशैलाधिपते स्वभावभूता प्रलयारभटी नटीं ततीक्षां प्रसभं ग्राहयसि प्रसत्तिलास्यं प्रणतप्रतिकूलमूलघाति प्रतिघः कोऽपि वृषाचलेश्वरस्य कलमेयवसापचायनीत्या करुणे किङ्करतां तवोपयाति अबहिष्कृतनिग्रहान् विदन्तः कमलाकान्तगुणान् स्वतन्त्रताधीर् अविकल्पमनुग्रहं दुहानां भवतीमेव दये भजन्ति सन्तः कमलानिलयस्त्वया दयाळुः करुणे निष्करुणा निरूपणे त्वम् अत एव हि तावकाश्रितानां दुरितानां भवति त्वदेव भीतिः अतिलङ्घितशासनेष्वभीक्ष्णं वृषशैलाधिपतिर्विजृम्भितोष्मा पुनरेव दये क्षमानिदानैः भवति माद्रियते भवत्यधीनैः करुणे दुरितेषु मामकेषु प्रतिकारान्तरदुर्जयेषु खिन्नः कवचायितया त्वयैव शार्ङ्गी विजयस्थानमुपाश्रितो वृषाद्रिं मयि तिष्ठति दुष्कृतां प्रधाने मितदोषानि तरान् विचिन्वते त्वम् अपराधगणैरपूर्णकुक्षिः कमलाकान्तदये कथं भवित्री अहमस्म्यपराधचक्रवर्ते करुणे त्वञ्च गुणेषु सार्वभौमे विदुषी स्थितिमीदृशीं स्वयं मां वृषशैलेश्वरपादसात् कुरु त्वम् अशिथिलकरणेऽस्मिन् अक्षतश्वासवृत्तौ वंशिगमनयोग्ये वासमासादेयं वृषगिरिकटकेषु व्यञ्जयत्सु प्रतीतैः मधुमदनदये त्वां वारिधाराविशेषैः अविदितनिजयोगक्षेममात्मानभिज्ञं गुणलवरहितं मां गोप्तुकामादये त्वं परमति चतुरैस्ते विभ्रमैः श्रीनिवासे बहुमतिमनपायां विन्दसि श्रीधरण्योः फलवितरणदक्षं पक्षपातानभिज्ञं प्रगुणमनुविधेयं प्राप्य पद्मासहायं महति गुणसमाजे मानपूर्वं दये त्वं प्रतिपदसि यथार्यं पाप्मनां मामकानाम् अनुभवितुमघोगं नाळमागामि कालः प्रशमयितुमशेषं निष्क्रियाभिर्न शक्यं स्वयमिति दये त्वं श्रीकृतः श्रीनिवास शिथिलितभवभीतिश्रेयसे जायसे नः अवतरणविशेषैरात्मलीलापदेशैः अवमतिमनुकम्पे मन्दचित्तेषु विन्दन् वृषभशिखरिनाथस्त्वन्निदेशेन नूनं भजति शरणभाजां भाविनो जन्मभेदान् परहितमनुकम्पे भावयन्त्यां भवत्यां स्थिरमनुबधिहार्दं श्रीनिवासो दधानः ललितरुचिषु लक्ष्मे भूमनीलासु नूनं प्रथयति बहुमानं त्वत्प्रतिच्छन्दबुद्ध्या वृषगिरिसौधेषु व्याजतो वासभाजां दुरितकलुषितानां दूयमानादे त्वं कर्णविलयकाले कान्तिशीकस्मृतीनां स्मरयसि बहुलीलं माधवं सावधाना दिशि दिशि गतिविद्भिर्देशिकैर्नीयमाना स्थिरतरमनुकम्पे स्त्यानलग्ना गुणैस्त्वं परिगतवृषशैलं पारमारोपयन्ति भवजलधिगतानां पोतपात्री भवित्री परिमितफलसङ्गात् प्राणिनः किं पजानाः निगमविपणिमध्ये नित्यमुक्तानुषक्तं प्रसदनमनुकम्पे प्राप्तवत्या भवत्या वृषगिरिहरिनीलं व्यञ्जितं निर्विशन्ति त्वयि बहुमतिहीनः श्रीनिवासानुकम्पे जगति गतिमिहान्यां देवि सम्मन्यते यः सकल विबुधसिन्धौ सन्निकर्षे वहन्त्यां शमयति मृगदृष्टा वीचिका विपिपासाम्
ख्यातिं धनमनुचरानाधिराज्यादिकं वा काले दृष्ट्वा कमलवसतेरप्यकिञ्चित्कराणि पद्माकान्तं प्रणीतवतीं पालनेनन्यसाध्ये साराभिज्ञा जगति गतिरसंशयन्ते दये त्वां प्राजापत्यप्रभृतिविभवं प्रेक्ष्य पर्याय दुःखं जन्माकाङ्क्षन् वृषगिरिवने जग्मुषां तस्थुषां वा आशासानाः कतिचन विभो त्वत्परिष्वङ्गधन्यैः अंगीकारं क्षणमभिदये हार्दतुङ्गैरपाङ्गैः नाभीपद्मस्फुरणसुभगा नव्यनीलोत्पलाभा क्रीडाशैलं कमपि करुणे वृण्वते वेङ्कटाख्यं शीतानित्यं प्रसदनवते श्रद्दधानावगाह्य दिव्या काचिज्जयति महती दीर्घिका तावकीना यस्मिन् दृष्टे तदितरसुखैर्गम्यते गोष्पदत्वं सत्यं ज्ञानं त्रिभिरवधिभिर्मुक्तमानन्दसिन्धं त्वत्स्वीकारात् तमिह कृतेन सूर्यवृन्दानुभाव्यं नित्यापूर्वं निधिमिवदये निर्विशन्त्यञ्जनाद्रौ सारं लब्धा कमपि महतः श्रीनिवासाम्बुराशेः काले काले घनरसवते कालिकेवानुकम्पे व्यक्तोन्मेषा मृगपतिगिरौ विश्वमाप्याययन्ति शीलोपज्ञं क्षरति भवते शीतलं सद्गुणौघम् भीमे नित्यं भवजलनिधौ मज्जतां मानवानाम् आलम्बार्थं वृषगिरिपतिस्त्वन्निदेशात् प्रयुङ्क्ते प्रज्ञासारं प्रकृतिमहता मूलभागेन जुष्टं शाखाभेदैः शुभगमनघं शाश्वतं शास्त्रपाणिं विद्वत्सेवा कतकनिकषैर्वीतपङ्काशयानां पद्माकान्तः प्रणयति दये दर्पणन्ते स्वशास्त्रम् लीलादक्षां त्वदनवसरे लालयन् विप्रलिप्सां मायाशास्त्राण्यपि शमयितुं त्वत्प्रपन्नप्रतीपाने दैवात् प्राप्ते वृषगिरितटं देहिने त्वन्निधानात् स्वामिन् पाहीत्यवशवचने विन्दति स्वापमन्त्यं देवश्रीमान् दिशति करुणे दृष्टिमिच्छन् त्वदीयाम् उद्घातेन श्रुतिपरिषदाम् उत्तरेणाभिमुख्यं श्रेयस्सूतिं सकृतविदये सम्मतां यः सखीन्ते शीतोदारामलभत जनः श्रीनिवासस्य दृष्टिं देवादीनाम् अयम् अनुणतां देहवत्तेऽपि विन्दन् बन्धान्मुक्तो बलिभिरनघैः पूर्यते तत्प्रयुक्तैः दिव्यापाङ्गं दिशसि करुणे येषु सद्देशिकात्मा क्षिप्रं प्राप्ता वृषगिरिपतिं क्षत्रबन्ध्वादयस्ते विश्वाचार्या विधिशिवमुखा स्वाधिकारोपरुद्धाः मन्ये माता जडैव सुते वत्सला मादृशे त्वम् अतिगर्भणापि जन्तुरधिगम्य दये भवते अशिथिलधर्मसेतुपदवीं रुचिरामचिरात् अमितमहोर्मिजालमतिलङ्घ्य भवाम्बुनिधिं भवति विषाचलेशपदवर्तननित्यधने अभिमुखभावसम्पदभिसम्भविनां भविनां क्वचिदुपलक्षिता क्वचिदभङ्गुरगूढगतिः विमलरसावहा वृषगिरीशदये भवति सपति सरस्वती वशमयत्यघमप्रतिघम् अपि करुणे जनश्च तरुणेन्तु विभूषणताम् अपि कमलासनत्वं विधाम वृषाद्रिपतेः तरतमतावशेन तनुतेन नुते विततिः परिहितवर्ष्मणा परिपचेलिमकेलिमति धृतभुवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनाथपादपरिरम्भवती भवति अविदितवैभवापि सुरसिन्धुरिवातनुते सगदवगाहमानमपतापमपापमपि निगमसमश्रिता निखिललोकसमृद्धिकरे भजदगकूलमुद्रुजगतिः परिदत्तहिता प्रकटितहंसमत्स्यकमठाद्यवतारशता विबुधसरिच्छयं वृषगिरीशदये महसे जगति मितं पचात्वैदरादुतये तरला फलनियमोज्झिता भवति सन्तपनाय पुनः
त्वमिह निरङ्कुश प्रशकनादि विभूतिमते पितरसि देहिनां निरवधिं वृषशैलनिधिं सकरुणलौकिक प्रभु परिग्रह निग्रहयोः नियतिमुपाधिचक्र परिवर्त्य परम्परया वृषभमहीधरेश करुणे वितरङ्गयतां श्रुतिमित सम्पदि त्वयि कथं भविता विषयः वृषगिरिकृष्णमेघजनितां जनितापहरां त्वदभिमतिं सुवृष्टिमुपजीव्य निवृत्तदृशः बहुषु जलाशयेषु बहुमानमपोह्यदये न जगति सत्पथं जगति चातकवत्कृतिनः त्वोदयतूलिकाभिरमुना वृषशैलजुषा स्थिरतरशिल्पिनैव परिकल्पितचित्रधियः यतिपतियामुनः प्रभृतयः प्रथयन्ति दये जगति हितन्ननस्त्वयि भरन्यसनादधिकम् मृदुहृदये दये मृदितकामहिते महिते धृतविबुधे बुधेषु विददात्मधुरे मधुरे वृषगिरि सार्वभौमदयिते मयिते महते भौकनिधे निधे हि भवमूलहरां लहरीम् अकूपारैरेकोदक समय वैतण्डिकजवैः अनिर्वाप्यां क्षिप्रं क्षपयितुम् अविद्याख्यबडवाम् कृपे त्वं तत्तादृक्प्रतिमवृषपृथ्वीधरपति स्वरूपद्वैगुण्यद्विगुण निजबिन्दुः प्रवसि विवित्सा वेताళी विगम परिशुद्धेऽपि हृदये पटुप्रत्याहार प्रभृति पुटपाक प्रचकिताः नमन्तस्तां नारायण शिखरि कूटस्थकरुणे निरुद्ध त्वद्रोहान् नृपति सुतनीतिं न जहति अनन्याधीनः सन्भवति परतन्त्रः प्रणमताम् कृपे सर्वद्रष्टा न गणयति तेषामपकृतिम् पतिस्त्वत्पारार्थ्यं प्रथयति वृषक्ष्माधरपतिः व्यवस्थां वैयात्यादिति विघटयन्ते विहरसे अपां पत्युः शत्रो न सहन मुनेर्धर्मनिगणम् कृपे काकस्यैकं हितमिति हिनस्ति स्म नयनम् विलीनस्वातन्त्र्यो वृषगिरिपतिस्त्वद्विहृतिभिः दिशत्येवं देवो जनितसुगतिं दण्डनगतिं निषादानां नेता कपिकुलपतिः कापि शबरी कुचेलः कुब्जासा व्रजयुवतयो माल्यकृतिते अमेषां निम्नत्वं वृषगिरिपतेरुन्नतिमपि प्रभूतैः श्रोतोभिः प्रसवमनुकम्पे समयसि त्वया दृष्टस्तुष्टिं भजति परमेष्ठीर्जपदे महन्मूर्तिरष्टो विहरति मृडाने परिवृढा बिभर्ति स्वाराज्यं वृषशिखरि सिंगारिकरुणे सुरासेरो देवासुरसमरनासेरसुभटः दये दुग्धोदन्वद्व्यतियुतसुधा सिन्धुनयतः त्वदाश्लेषान्नित्यं जनितमृतसञ्जीवनदशाः स्वदन्ते दान्तेभ्यः श्रुतिवदनकर्पूरगुलिका विषण्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः जगज्जन्मस्थेम प्रलयरचना केलिरसिकः विमुक्त्येकद्वारं विघटितकवाटं प्रणयिनाम् इति त्वय्यायत्तं द्वितीयमुपधीकृत्य करुणे विशुद्धानां वाचां वृषशिखरिनाथस्तुतिपदम् कलिक्षोभोन्मीलक्षिति कलुषकूलङ्कषजवैः अनुच्छेतैरेतैरवटतटवैषं नरहितैः प्रवाहैस्ते पद्मासचर परिष्कारिणि कृपे विकल्पन्ते नल्पाः वृषशिखरिणो निर्झरगुणाः खिलं चेतोवृत्तेः किमिदमिति विस्मेरभुवनं कृपे सिंहक्ष्माभत्कृतमुखचमत्कारकरणं भरन्यासच्छन्न प्रबल विजिन प्राभृतभृतां प्रतिप्रस्थानन्ते श्रुतिनगर शृङ्गाडगजुषः त्रिविधचित् सत्तास्थेम प्रवृत्ति नियामिका वृषगिरि विभोरिच्छा सात्वं परैरपराहता कृपण भरभत्किं कुर्वाण प्रभूत गुणान्तरा वहसि करुणे वैचक्षण्यम् अधीक्षण साहसे वृषगिरिपतेर्हृद्या विश्वावतार सहायिनी क्षमित निखिला वद्या देवी क्षमादि निषेविता भुवन जननी पुंसां भोगापवर्ग विधायिनी
पितमसि पदे व्यक्तिं नित्यां बिभर्षितये स्वयं स्वयमुदैरसिद्धाद्याविष्कृताश्च शुभालयाः विविध विभवव्यूहावासाः परञ्च पदं विभोः वृषगिरिमुखे श्वेतेष्विच्छावधिप्रतिलब्धये दृढविनिहिता निःश्रेणिस्त्वं दये निजपर्वभिः हितमिति जगद्दृष्ट्या क्लृप्तैरक्लृप्तफलान्तरैः अमतिविहितैरन्यैर्धर्मायितैश्च यदृच्छया परिणतबहुच्छद्मा पद्मासहाय दये स्वयं प्रतिशसि निजाभिप्रेदं नः प्रशाम्यदपत्रपा अतिमिति शिवैरैश्वर्यैः आत्मानुभूतिरसैर्जनान् आहृदयमिहोपच्छन्त्यैषाम् असङ्गदशार्थिनी त्रिषुजरदातीर्थस्नानक्रमक्षपितैनसाम् वितरसि दये वीतातङ्गा वृषाद्रिपदे पदम् वृषगिरिसुधासिन्धौ जन्तुर्दये निहितस्त्वया भवभयपरीतापच्छित्यै भजन्नघवर्षणम् मुषितकलुषो मुक्तेरग्रेसरैरभिपोर्यते स्वयमुपरतैः स्वात्मानन्दप्रभत्यनुबन्धिभिः अनितरजुषामन्तर्मूलेऽप्यपाय परिप्लवे कृतविदनघा विच्छित्यैषां कृपेयमवश्यताम् प्रबदनफलप्रत्यादेशप्रसङ्गविवर्जितम् प्रतिविधि उपाधत्से सार्धं वृषाद्रिहितैषिणा क्षणविलैनां शास्त्रार्थानां फलाय निवेशिते सुरपितृगणे निर्वेशात् प्रागभिप्रलयं गते अधिगत वृषक्ष्माभन्नाथामकालवशम्पदाम् प्रतिभुवमिगव्याचक्यस्त्वां कृपे निरुपप्लवाम् तुदुपसनादद्य शोभा महाप्रलयेऽपि वा वितरति निजं पादाम्भोजं वृषाचलशेखरः तदिह करुणे तत्तत्क्रीडा तरङ्गपरम्परातरतमतया जुष्टायास्ते दुरत्ययतां विदुः प्रणीतधियां त्वत्सम्पृक्ते वृषाद्रिशिखामणौ प्रसृमरसुधाधाराकारा प्रसीदति भावना दृढमति दये दत्तास्वादं विमुक्तिबलाहकं निभृतकर्तोरिध्यायन्ति स्थिरासे जातकाः कृपे विगतवेलया कृतसमग्रपोषैस्त्वया कलिज्वलनदुर्गते जगति कालमेघायितं वृषक्षितिधरादिषु स्थितिपदेषु सानुप्लवैः वृषात्रिपतिविग्रहैर्व्यपगताखिलावग्रहैः प्रसोयविविधं जगत्तदभिवृद्धये त्वं दये समेक्षणविचिन्तनप्रभृतिभिः स्वयं तादृशैः विचित्रगुणचित्रितां विविधदोषवैदेशिकीम् वृषाचलपदे स्तनुं विशसि मत्स्यकूर्माधिकाम् युगान्तसमयोचितं भजति योगनिद्रारसम् वृषकृतिभृतेश्वरे विहरणक्रमाज्जाग्रति उदीर्न चतुरन्न वेकदन वेदिनीं मेदिनीं समुद्धृतवदीदये त्वदभिजुष्टया दमष्ट्रया सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्वधि परिस्फुरद्भ्रुकुटिकेऽपि वक्त्रे कृते दये वृषगिरेषु दद्दर्जडिम्बदत्तस्तना सरोजसदृशा दिशा समुदिता कृतिर्दिश्यसे प्रसक्तमधुराविधिप्रणीतैः समर्योदकैः समस्तदुरितच्छिदानिगमगन्धिना त्वं दये अशेषमविशेषतत्रिजगदञ्जनाद्रीशितुः चराचरमचीकरश्चरणपङ्कजेनाङ्कितम् परस्वतपोधनप्रधनसत्कुतोपाकृत कृतीश्वर पशुक्षरक्षयज कुङ्कुमस्थासकैः वृषाचलदयालुनाननुविहर्तुमालिप्यथाः निधाय हृदये ते निहितरक्षितानां हिदम् कृपे कृतजगद्धिते कृपणजन्तुचिन्तामणे रमासाचरं क्षितौ रघुधुरेण यद्यात्तया व्यभज्यत सरित्वतिस्तगतमेक्षणात्तक्षणात् प्रकृष्टबहुपातकप्रशमहेतुना सेतुना कृपे परवतस्त्वया वृषगिरीसुतः क्रीडितं जगद्धितमशेषतस्तदिदमित्थमर्थाप्यते मदच्छलपरिच्युतप्रणतदुष्कृतप्रेक्षितैः हतप्रबलदानवैर्हरधरस्येलाशतैः प्रबोधविबुधद्विषद्भरणखिन्नविश्वम्भरा भरापनयनच्छलात्त्वमवतार्यलक्ष्मीधरम्
निराकृतवदेदये निगमसौधदीपश्रिया विपश्चिदविगीतया जगति गीतयान्धं तमः वृषाद्रिहयसादिरप्रबलदोर्मरुत्रेङ्खितः द्विषात्पुटदडिद्गुणस्तदवसेकसंस्कारवान् करिष्यति दये कलिप्रबलधर्मनिर्मूलनः पुनः कृतयुगाङ्कुरं भुवि कृपाणधाराधरः विश्वापकारमिति नाम सदा दुहानाम् अद्यापि देवि भवतेमवधीरयन्तं नाथे निवेशे विषात्रिपदो देत्वं नस्तस्वरक्षणभरं त्वयि मां त्वयैव नैसर्गिकेण तरसा करुणे नियुक्ता निम्नेतरेऽपि मयि ते विततिर्यदि स्यात् विस्मापयेद्विषगिरीश्वरमप्यवार्य वेलातिलङ्घनदिशेव महाम्बुराशेः वज्ञातशासनगतिर्विपरीतवृत्त्या वृत्रादिभिः परिचितां पदवीं भजामि एवं विधे वृषगिरीशदये मयि त्वं दीने विभोशमयदण्डधरत्तलीलां मासाहसोक्तिघनकञ्चुहवञ्चितान्यः पश्यत्सुतेषु विददाम्यति साहसानि पद्मासाय करुणेन ऋणस्य गन्तं घोरं कुलिङ्गशकुनेरिव चेष्टितं मे विक्षेपमर्हसि दये विपुलायितेऽपि याजं विभाव्य वृषशैलपतेर्विहारं स्वाधीनसत्त्वतरणि स्वयमत्र जन्तौ राघीयसे दृढधरा गुणवागुरात्वं सन्तन्यमानमपराधगणं विचिन्त्य त्रस्यामि हन्त भवतीं च विभावयामि अह्नाय मे वृषगिरीशदये जहीमाम् आशीविषग्रहणकेलिनिभामवस्थाम् औत्सुक्यपूर्वमुपहर्य महापराधान् मातः प्रसादयितुमिच्छति मे मनस्ताम् आलिख्यतान् निरवशेषमलब्धतृप्तिः ताम्यस्य वृषगिरीशधृतादये त्वं जह्याद्विषाजलपदे प्रतिघेऽपि न त्वाम् गर्भोपतप्तैव शीतलतामुदन्वान् सा मामरुन्धुतभरन्यसनानुवृत्तिः तद्वेक्षणैः स्पृशदये तव केलिपद्मैः दृष्टेऽपि दुर्बलधियं दमनेऽपि दृप्तं स्नात्वा विधूलिरसिकं भजनेऽपि भीमं बद्ध्वा गृहाणवृषशैलपतेर्दये मां त्वद्वारणं स्वयमनुग्रह शृङ्खलाभिः नातः परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादं बद्धातरो वृषगिरे प्रणयी यथासौ मुक्तानुभूतिमियदास्यति मे मुकुन्दः नातः परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादं बद्धातरो वृषगिरे प्रणयी यथासौ मुक्तानुभूतिमियदास्यति मे मुकुन्दः निःसीम वैभोजुषां विशतां गुणानां स्तोतद्दये वृषगिरीशगुणेश्वरीं त्वां तैरेव नूनमवशेरभिनन्दितं मे सत्यापितं तव बलादकुतो भयत्वम् अद्यापि तद्वृषगिरीशदये भवत्याम् आरम्भमात्रमनिदं प्रथमस्तुतीनां सन्दर्शितस्वपरनिर्वहणा सहेथाः मन्दस्य साहसमिदं त्वयि वन्दिनो मे प्रायोदये त्वदनुभावमहाम्बुरासौ प्राचेतस प्रभृतयोऽपि परं तटस्थाः तत्रावतीर्णम् अतलस्पृशमाप्लुतं मां पद्मावतेः प्रहसनोचितमाद्रियेथाः वेदान्तदेशिकपदे विनिवेश्य बालं देवो दयासद्गमेतदवादयन् मां वैहारिकेण विधिना समये गृहीतं वीणाविशेषमिव वेङ्कटशैलनाथः वेदान्तदेशिकपदे विनिवेश्य बालं देवो दयासद्गमेतदवादयन् मां वैहारिकेण विधिना समये गृहीतं वीणाविशेषमिव वेङ्कटशैलनाथः अनवधिमधिकृत्य श्रीनिवासानुकम्पाम् अविदतविषयत्वाद् विश्वमव्रीडयन्ति विविधकुशलनीवी वेङ्कटेशप्रसूता स्तुतिर्यमनवद्या शोभते सत्त्वभाजाम्
शतकमिदमुदारं सम्यगभ्यस्यमानान् वृषगिरिमधुरह्यं व्यक्तमालोकयन्ति अनितरशरणानामाधिराज्येऽभिषिञ्चेत् शमितविमितपक्षा शार्ङ्गधन्वानुकम्पा विश्वानुग्रहमातरं व्यतिषज स्वर्गापवर्गां सुधा सध्रीचेमिति वेङ्कटेश्वर कविर्भक्त्या दयामस्तुता पद्यानां यद्विधेय भगवत्सङ्कल्पकल्पध्रुमात् जञ्झामारुतधूतचूतनयतः सम्पादिकोऽयं क्रमयः कामं सन्तुमिधः करम्बिदगुणावद्यानि पद्यानि नः कस्यास्मिन् सदके सदम्बुकदके दोषस्वदिक्षाम्यते निष्पत्योः वृषाद्रिनिर्झरझरत्कारच्छलेनोच्छलन् वीरालम्बर दिव्यदम्पतिदया कल्लोलकोलाहलः कामं सन्तुमिधः करम्बिदगुणावद्यानि पद्यानि नः कस्यास्मिन् सदके सदम्बुकदके दोषस्वदिक्षाम्यते निष्पत्योः वृषाद्रिनिर्झरझरत्कारच्छलेनोच्छलन् दीनालंबन दिव्य दंपतिदया कल्लोल कोलाहलः कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। इति श्री कवितार्किक सिंह सर्वतंत्र स्वतंत्र श्री वेदांताचार्य कृतिषु दयाशतकं संपूर्णम्।